अभिवादये अहमस्मि रेखा अत्र भवतां भवतीनाञ्च स्वागतं डीडी न्यूज वार्ता प्रसारणेस्मिन् अथ वार्ताः। तुर्की देशे सैन्यदलेन सत्ता परिवर्तनाय सबलं प्रयासाः विधीयन्ते। राजधान्याम् इस्तांबुल नगरे युद्धपोत सैन्य विमानानां संचालनं दृश्यते। संकटेस्मिन् राष्ट्रपतिः तैयब उर्दुगानः न्यगादीत् यत् अस्य सत्ता परिवर्तन संबंधी प्रयासस्य नूनमेव अवमर्दनं करिष्यते। तुर्की प्रधानमन्त्रिणा अभाषि यत् एतावता स्थितिः नियन्त्रिता अस्ति। प्रधानमन्त्री अद्य अन्ताराज्यीय परिषदः विशिष्टोपवेशनस्य आध्यक्षं निर्वक्ष्यति। दशवर्षानन्तरम् आयोज्यमाणे अस्मिन् उपवेशने समेषां प्रदेशानां केन्द्रशासित प्रदेशानां च मुख्यमन्त्रिणः भागं गृहीष्यन्ति, यस्मिन् अन्ताराज्यीय प्रकरणेषु आन्तरिक सुरक्षा विषये च चर्चा भविता। विदेशमन्त्रालयस्य प्रवक्ता विकासस्वरूपः समभाषीत् यत् जम्मूकश्मीरस्य स्थितिम् आश्रित्य पाकिस्तानमन्त्रिमण्डलेन यन्निर्णीतं तत् भारतं पूर्णतया न्यक्करोति। सोवोचत् यत् भारतस्य आन्तरिकविषयेषु हस्तक्षेपाय पाकिस्तानदेशः कथमपि अधिकृतो नास्ति। तेनाभाषि यत् पाकिस्तानेन प्रतिबन्धितसङ्घटनस्य आतङ्किनां यथा महिमामण्डनं क्रियते तेन तस्य सहानुभूतिः कस्मिन् पक्षे वर्तते इति स्फुटं भवति। सम्प्रति द्रुतवार्ताः। विश्वयुवकौशलदिवसम् उपलक्ष्य ह्यः राष्ट्रपतिः भारतकौशलप्रतियोगितां समुद्घाटयत्। अवसरेऽस्मिन् प्रधानमन्त्रिकौशलविकासयोजनायाः प्रथमः वार्षिकोत्सवोऽपि समनुष्ठितः। दिल्ल्याम् आयोजिते एकस्मिन् कार्यक्रमे वित्तमन्त्री अरुणजेटली लक्ष्मीपतसिंघानिया IIM राष्ट्रियनेतृत्वपुरस्कारं प्रादात्। अरुणाचलप्रदेशे प्रवर्तमाने राजनैतिकद्वन्द्वे बहुमतं प्रमाणयितुं नबामतुकीवर्यस्य अतिरिक्तसमयसम्बन्धियाचनां निराकृत्य राज्यपालेन अद्यैव बहुमतप्रमाणाय असावादिष्टः। केन्द्रीयमानवसंसाधनविकासमन्त्रिणा प्रकाशजावडेकरेण गृह्योधस्य गुणवत्तां प्रवर्धयितुं भारतीय प्रौद्योगिकसंस्थानानि आदिष्टानि। ह्यः IIT दिल्ली इत्यस्य कार्यक्रमैकस्मिन् तेनागादि यत् उच्चशिक्षणसंस्थानेषु शोधकार्यं समुन्नेतुं प्रशासनं भूयिष्ठराशिं निवेशयति। मध्यप्रदेशे जनानां जीवने आनन्दस्तरं वर्धयितुं अचिरादेव आनन्दविभाग इति नाम्ना नूतनः विभागः प्रवर्तयिष्यति। एतदर्थं ह्यः शिवराजमन्त्रिमण्डलेन अनुमतिर्दत्ता। उच्चतमन्यायालयेन आगस्टा वेस्टलैण्ड अतिविशिष्टयानव्यापारप्रवञ्चनप्रकरणस्य अन्वीक्षणं विशिष्टन्यायालयस्य पर्यवेक्षणे कर्तुं मनोहरलालशर्मणः याचिका निरस्तीकृता। केन्द्रीय कृषिमन्त्री राधामोहनसिंहः ह्यः हैदराबादे भारतीय कुक्कुटपरिसङ्घस्य 28वें वार्षिकोपवेशने भागमग्रहीत्। अवसरेऽस्मिन् तेन कुक्कुटोत्पादनसम्बन्धिसम्भावनानां तद्व्यापारवृद्धेः क्षेत्रेऽस्मिन् विविधसमस्यानां केन्द्रशासकीयविविधसहायतानाञ्च विषये स्वमतम् उपस्थापितम्। स्वास्थ्यसम्बन्धिजागृतेरभिवर्धनाय रोगसम्बन्धिसूचनोपलब्धये च स्वास्थ्यमन्त्रालयस्य विविधयोजनानां दूरदर्शनमाध्यमेन सम्प्रसारणार्थं स्वास्थ्यमन्त्रालय दूरदर्शनयोर्मध्ये एका सम्मतिरभूत्। एकवर्षावधिके सम्मतिपत्रैकस्मिन् दूरदर्शनस्य महानिदेशकेन सुप्रिया साहू महाभागया, स्वास्थ्यमन्त्रालयस्य संयुक्तसचिवेन वन्दना गुरुनानी महोदया च हस्ताक्षरं कृतम्। गतवर्षे व्यावसायिक मुष्टिप्रहारक्रीडायां प्रविष्टः भारतीय मुष्टिप्रहारक्रीडकः विजेन्द्रसिंहः स्वपदकाभिरक्षणे सफलो भविष्यति वा न वा इति अयं निर्णयः अद्य दिल्ल्याम् आयोजितायां WBO एशिया पैसिफिक् विशिष्टमध्यमभारस्पर्धायां भविता। युवक्रीडकस्य रामकुमार रामानाथनस्य एवं वरिष्ठस्य मिनैनी साकेतस्य स्वस्वैकल लॉन टेनिस स्पर्धायां विजयात् भारतं दक्षिण कोरियापेक्षया डेविस कप प्रतियोगितायां अंकद्वयेन अग्रवर्ति अभूत्। डीडी न्यूज दर्शकाः सविनयं ज्ञाप्यन्ते यद् वार्तावली इति साप्ताहिक संस्कृत कार्यक्रमस्य प्रसारणम् अद्य सायं 7:30 भविष्यति। एतस्य च पुनः प्रसारणं रविवासरीय मध्याह्ने 12:00 भविता। राग या द्वेष का अनुभव नहीं होता। हंसो यथा क्षीरमिवाम्बु मध्या। हमारे लाइक और खिदमत। तुम्हारा नाम शेर खान है? इस इलाके में नए आए हो साहब, वरना शेर खां को कौन नहीं जानता। ये शादी नहीं होगी सरदार। सरदार, सरदार,
वार्ता संस्करणमेतत् सम्पद्यते अधुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः भूयात् तावत् मङ्गलम्।